आज मैं श्रीमद् भागवत महापुराण की प्रथम खंड के सप्तम स्कंद के अथ नवमोध्याय नवमाध्याय प्रहलाद जी के द्वारा नृसिंह भगवान की स्तुति संस्कृत में। सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालाक्षि विद्यां देहि नमस्तुते। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। नारद उवाच एवं सुरादय सर्वे ब्रह्मरुद्रपुरसरा नोपैतुमासकन्मन्यो संरम्भं सुदुरासदम्। साक्षात् श्रीप्रेषिता देवैर्दृष्ट्वा तन्मदद्भुतम् अदृष्टा श्रुतपूर्वत्वात् सा नोपेयाय शङ्किता। प्रह्लादं प्रेषयामास ब्रह्मा वै स्थितमन्तिके तात प्रशमयोऽपि स्वपित्रे कुपितं प्रभुम्। तथेति शनकैराजन् महाभागवतोर्वक उपेत्य भुवि कायेन ननाम विधृताञ्जलि। स्वपादमूले पतितं तमर्भकं विलोक्य देव कृपया परिप्लुत उत्थाप्य तच्छीर्ष्णय ददात कराम्बुजं कालाहि वित्रस्तधियां कृता वयम्। सततकरस्पर्शधुताखिलासुव सपद्य विव्यत परात्मदर्शन तत्पादे पद्मं हृदि निर्वृतो दधौ हृष्यत्तनु क्लिनन् हृदश्रुलोचन। अस्तौ सिद्धधरिमेकाग्रमनसा सुसमाहिता प्रेम गद गद प्रेम गद गदया वाचा तन्यस्तहृदयेच्छन्। प्रह्लादवाच ब्रह्मादय सुरगणा मुनियोऽथ सिद्धा सत्त्वैकतान् मतयो वचसां प्रवाहे। नाराधितुं पुरगुणैरधुनापि पिप्रो किं तोष्टुमर्हति समे हरिरुग्रजाते। मन्ये धनाभिजनरूपतपश्रुतौजस्तेज प्रभावबलपौरुषबुद्धियोगा नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतो स भगवन् गजयोत्थपाय पाय। विप्रादिसङ्गुणयुतादरविन्दनाभ पादारविन्द विमुखाच्च वपचं वरिष्ठम्। मन्ये तदर्पितमनुवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानम्। नैवात्मन प्रभुरयं निजलाभपूर्णो मानं जनादविदुष करुणो वृणीते। यदयजनो भगवते विदधीत मानं। तच्चात्मनि प्रतिमुखस्य यथा मुखश्री। तस्मादहं विगतविक्लवैश्वरस्य सर्वात्मना मयि गृह्णामि यथा मणिसम्। नीचो जया गुणविसर्गमनुप्रविष्ट पूयेत येन हि पुमान् नुवर्णितेन। सर्वे यमी विधिकरास्तव सत्त्वधामणो ब्रह्मादयो वयमिवेशन चोदवीजन्तः। क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारे। तद्यच्च मन्युमसुरश्च तस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या। लोकाच निर्वृत्तिमिता प्रतियन्ति सर्वे रूपं नृसिंहविभयाय जनाय स्मरन्ति। दिव्यजित तेति भयानकाश जीवार्कनेत्र भ्रुकुटीरवसो वृद्रष्टान्। आन्ध्रस्रजछतजकेसरशङ्कुकर्णान् निर्रादवीतदिगिवादरिविन्नखाग्रान्। तस्थोऽस्म्यहं कृपणवत्सलदोषहोग्र संसारचक्रकदनाग्रसतां प्रणीत। वर्धस्वकर्मविरुसत्तमतेऽङ्घ्रिमूलं प्रीतोपवर्गशरणं हव्यसे कदानु। यस्मात् प्रिया प्रिय वियोगशयोगजन्म शोकाग्निना सकलयोनिषुदयमान। दुःखौषधं तदपि दुःखमतद्धियाहं भूमन् भ्रमामि वद मे तव दास्ययोगम्। सोऽहं प्रियस्य सुहृद परदेवताय लीलाकथास्तव नृसिंहविरञ्च गीता। अञ्जस्थितर्म्यनु गृह्णन् गुणभिप्रमुक्तो दुर्गाणि ते पदयुगालयहंससङ्ग। बालस्य नेहशरणं पितरो नृसिंह नाथस्य चागदमुदन्वति मञ्जतो नो। तप्तस्य तत्प्रतिविधिर्यैजाज्यशिष्टस्तावद् विभो तनुभृतां त्वदुपेक्षितानाम्। यस्मिन् यतो यर्हियेन येन च यस्य यस्मान् यस्मै यथा यदुत यस्त्वपरपरो वा। भावः करोति विकरोति पृथक् स्वभाव संचोदितस्तदखिलं भवतः स्वरूपम्। मायामन सृजति कर्ममयं बलीय कालेन चोदितगुणानुमतेन पुंसः। छन्दोमयं यद जयार्पित षोडसारं संसार चक्रमज कोटि तरेत त्वदन्यम् तितरेत त्वदन्यम् सतं हि नेत विजितात्मगुण स्वधाम्ना कालो वशीकृत विसृज विसर्ग शक्ति चक्रे विश्रेष्ठ मजयेश्वर षोडसारे निष्पिंड मानमुपकर्ष विभो प्रपन्नम्। दृष्टा मया दिवि विभोऽखिल देष्ण्यपाना मायो श्रियो विभव एच्छति अञ्जनोऽयम्। यस्मत्पितो कुपितहास विजृम्भित भ्रू विस्फुर्जितेन लुलिता सतु ते निरस्त। तस्मान्मुस्तनुभृताममाशिषोऽज्ञ आयुष्यं विभवमोन्द्रिय मेन्द्रियमाविरिञ्चाम् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनय मां निजवृत्ते पार्श्वम्। कुत्रासि सश्रुतिसुखा मृगतृष्णरूपा क्वेदं कलेवरम् अशेषरुजां विरोह। निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवै समयन्दुरापै। क्वाहं रज प्रभव इस तमोदिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा। न ब्रह्मणो न तु भवस न वैरमाया यन्मेऽर्पिता शिरसि पद्मकर प्रसाद। नैषा परावरमतिर्भवतु ननुष्याज जन्तुर्यतात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादा सेवानुरूपमुदयो न परावरतुम्। एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुज प्रपतन् प्रसङ्गान्। कृत्वात्मसात् सुरर्षिणा भगवन् गृहीता सोऽहं कथं नो विसृजे तव भृत्यसेवाम्। मत्प्राणरक्षणमनन्त पितुर्मदस्य मन्ये स्वभृतऋषिवाक्यमृतं विधातुम्। खड्गं प्रगृह्य यदवोचद सद्विधित्सु त्वामीश्वरो मदपरोवतं परोवतुकं हरामि। एकस्त्वमेव जगदेतद् एकस्त्वमेव जगदेतद् मोश्चयत् स्वमाद्यन्तयो पृथगवस्यसि मध्यतश्च। सृष्ट्वा गुणव्यतिकरं निजमायेदं निजमाय एदं नानेव तैरवसितस्तदनुप्रविष्ट। त्वं वा इदं सदसदेश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं व्यपार्था। यद यस्य जन्म निधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवधिष्ठतमो। न सेदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निज सुखानुभवो निरीह। योगेन मिलित दृगात्मनिपीतनिद्र योगेन मिलित दृगात्मनिपीतनिद्र तुर्ये स्थितो न तु तमो न गुणांश योक्षे। युङ्क्षे तस्यैव ते वपुरिदं निजकालसत्या संचोदित प्रकृतिधर्मणात्मगुणम्। अम्बस्यनन्तस्य नादविरमत्समाधे नावेरभूत स्वकणिकावटवन्माब्जम्। तत्संभव कविरतोऽन्यदः पश्यमानस्त्वां बीजमात्मनि ततं सवैर्विचिन्त्य नाविन्ददब्धशतमप्सु निमज्जमानो नाविन्ददब्धशतमप्सु निमज्जमानो यजातिङ्कुरे कथमो कुलवेत बीजम्। सत्वात्मयोनिरतिविस्मित आस्थितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावा त्वामात्मनि स भुवि गन्धमिवाति सूक्ष्मं भूतेन्द्रिया समयमये विततं ददर्श। एवं सहस्रवदनाङ्घ्रिशिरकरोरु नासासकर्णनयनावरणायुधान्यं मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्च। तस्मै भवान् हयशिरस्तनुवं च बिभ्रद् वेदद्रुहावति वलो मधुकैटवाख्यो। हत्वा नयच्छ्रुतिगणंस्तुरजस्तमश्च सत्वं तव प्रियतमं तनुमामनन्ति। गीतं नृतिर्यगृषिदेवजसावतारेर्लोकान् विभावयसि हंसि जगत्प्रतीपान्। धर्मं महापुरुषपाशयुगानुवृत्तं छन्नकलो यदभवस्त्रियुगोत सतत्वं जुगोत सत्वं। नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरित दुष्टं असाधु तीव्रं कामातुरं हर्षशोकवयसनार्थं तस्मिन् कथं तव गतिं विमृशामि दीनो। जीवैकतोच्युत विकर्षति मा वितृप्तां शिष्णोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित्। घ्राणोऽन्यतश्च बलदृक् क्व च कर्म शक्तिर्। वयसपत्न्यैव गेह पतिं लूनन्ति। एवं स्वकर्म पतितं भववैतरण्यां मन्योन्यजन्म मरणासनभीतवीतम्। पश्यञ्जनं स्वपरविग्रहवैर्मैत्रं हन्तेति पारचरपि प्रीमूढमध्य। कोन्वत्र तेऽखिल गुरो भगवन् प्रयास उत्तारणेश भव संभव लोकहेतु। मूढेषु वै मदननु मदनुग्रहात् बन्धो किं तेन ते प्रियजनाननुसेवतां। नैवो द्विजे परदुरत्यय वैतरण्यां तव वीर्यगायं मामृतमग्नचित्त। सोचे ततो विमुखचेतस इन्द्रियार्थ माया सुखाय वरमोद्वतो विमूढा। प्रायेण देवमुनय सविमोक्तकामा मौनं चरन्ति विजनेन परार्थनिष्ठा। नैतान् विहाय कृपणान् विमुमोचयेको नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्येत्। यन्मैथुनादिगृहमेति सुखाहितोक्षं कण्डूयनेन करयोरिव दुःखदुःखं तृप्यन्ति नेय कृपणा बहुदुःखभाज कण्डूतिवन् मनसिजं विषयेत धीरः। मौनव्रतश्रुततपोध्ययनं ध्ययन् स्वधर्म व्याख्यानो जप जप समादयापवर्ग्या। प्रायः परं पुरुषते त्वजितेन्द्रियाणां वाता भवन्त्युत न वात्र तुदम्बिकानां। रूपे इमे सदसति तव वेद सृष्टे बीजाङ्कुराविव न चानयद रूपकाश। योक्ता समक्षमुभयत्र विचिन्वते त्वां योगेन वनिमिव दारुषो नान्यतस्याम्। त्वं वायुरग्निरवनिर्वियदम्बुजम्बुमात्रा त्वं वायुरग्निरवनिर्वियदम्बुमात्रा प्राणेन्द्रियाणि हृदयं चिदनुग्रहस्य सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत् त्वदस्त्यपि मनोवचसा निरुक्तम्। नैते गुणान् गुणिनो महदादयो ये सर्वे मनः प्रवृत्तय सदैव मर्त्या। आद्यन्तवन्त उरुकाय विदन्ते हित्वा मेवं विमेष सुधियो विरमन्ति शब्दात्। तततिर्हत्तमनमस्तु ते कर्म पूजा कर्म स्मृति चरणयो श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनः परमहंस गतो लभेत्। नारद उवाच एतावद् वर्णिता गुणो भक्त्या भक्तेन निर्गुणं प्रह्लादं प्रणतं प्रीतो यत मन्युरभाषत। श्रीभगवानुवाच प्रह्लाद भद्र भद्रं ते प्रीतोऽहं ते सुरोत्तम वरं वृणि स्वाभिमतं कामपुरोऽस्म्यहं नृणां मां प्रणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तु रात्मानं तप्तुमर्हति। प्रणयन्ते यथा मां धीरा सर्वभावेन साधव श्रेयस्कामा भागा सर्वासामाशिषां पतिम्। एवं प्रलोभ्यमानोऽपि वरेर्लोकप्रलोभने एकान्ती त्वाद् भगवती नैच्छत् तान् सुरोत्तमान्। यदि श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादाचरिते भगवतस्तवो नाम नमो अध्याय। इस प्रकार श्रीमद् भागवत महापुराण की प्रथम खंड की सप्तम स्कंद के यथा नवमो अध्याय, नौवा अध्याय प्रहलाद जी के द्वारा भगवान की स्तुति यहाँ हिंदी संस्कृत में का के रूप में समाप्त होता है, ख के रूप में समाप्त होता है। श्रीमन नारायण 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 श्रीमन नारायण नारायण नारायण।